राजोवाच यैर्निरस्तो भवां लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम्। वैश्य उवाच एवमेतत्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानान्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्य च जायते। करोमि किं यन्न मनस्तेष्वप्रीतुषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितो विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्यौसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कदाः काश्चिश्चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवंस्ताम्यहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतुन्मुनिसत्तमा अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तदोज्जितः स्वजनेन च सन्त्यक्तस्तेषु हार्दीतध्याप्यति एवमेष तदाहं च द्वावप्यन्त्यतिदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवेत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यतधोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गञ्चान्वचञ्चुषु कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्राः साभिलाषान् सुतान् प्रति